श्रीमद् आद्यशङ्कराचार्यविरचित श्रीलिता पञ्चरत्नस्तोत्रम् प्रातः स्मरामि ललितावदनारविन्दम् बिम्बाधरं पृथुल आकर्णदीर्घनयनम् मणिकुण्डलाड्यं मन्दस्मितं मृगमदोज्ज्वलफालदेशम् प्रातर्भजामि ललिता भुजकल्पवर्णे रक्ताङ्गुलीयरसदङ्गुलीपल्लवाड्यं माणिक्य हेमवलयाङ्गदशोभमाना पुण्ड्रेक्षु चापकुसुमेषु सुनिर्दधानां ललिता चरणारविन्दम् भक्तेष्टदाननिरतं भव सिन्धुपोतं पद्मासनादिसुरनायकपूजनीयम् पद्माङ्कुशध्वज सुदर्शनलाञ्छनाढ्यम् प्रातस्तु वे परशिमां ललितां भवानीं त्रयन्तवेद्य विभवां करुणानवाद्याम् विश्वस्य सृष्टिविलय स्थितिहेतु विश्वेश्वरीं निगमवाङ्मनसाति दोरां वदामि ललिता तव पुण्यनाम कामेश्वरीति कमलेति महेश्वरीति श्रीशाम्भवीति जगतां जननी परेति वाग्देवतेतिवचसा त्रिपुरेश्वरेति यश्लोकपञ्चगमिदं ललिताम्बिकायाः सौभाग्यदं सुललितं पठते प्रभाते तस्मै ददाति ललिता झटिति प्रसन्ना विद्यां श्रियं विमलसौख्यमनन्तकीर्ति ॐ श्रीललितादेव्यै नमः